अथ श्री मीना पंचरत्नम् उद्यतमानुसहस्रकोटिसदृशां केयूरहारोज्ज्वलां बिम्बोष्ठिस्मितदन्तपङ्क्तिरुचिरां पीताम्बरालङ्कृतां विष्णुब्रह्मसुरेन्द्रसेवितपदां तत्त्वस्वरूपां शिवां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारानिधिम् मुक्ताहारलसत्कीटरुचिरां पूर्णेन्दुवक्त्रप्रभां सिञ्जन्नूपुरकिङ्किणीमणिधरां पद्मप्रभाभासुरां सर्वाभीष्टफलप्रदां गिरिसुतां वाणीरमासेवितां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधिम् श्रीविद्यां शिववामभागनिलयां ह्रीङ्कारमन्त्रोज्ज्वलां श्रीचङ्काङ्कितबिन्दुमध्यवसितं श्रीमत्सभानायिकां श्रीमत्षण्मुखविघ्नराजजननीं श्रीमज्जगन्मोहिनीं मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधाम् श्रीमत्सुन्दरनायिकां वयहरां ज्ञानप्रदां निर्मलां श्यामाभां कमलासनार्चितपदां नारायणस्यानुजां वीणावेणुमृदङ्गवाद्यरसिकां नानाविधां वम्बिकां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारानिधिम् नानायोगिमुनीन्द्रहेषु वसितिं नानार्थसिद्धिप्रदां नानापुष्पविराजिताङ्घ्रियुगलं नारायणेनार्चितां नादब्रह्ममयीं परात्परतरां नानार्थतत्त्वात्मिकां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधाम् उद्यतमानुसहस्रकोटिसदृशां केयूरहारोज्ज्वलां बिम्बोष्ठिस्मितदन्तपङ्क्तिरुचिरां पीताम्बरालङ्कृतां विष्णुब्रह्मसुरेन्द्रसेवितपदां तत्त्वस्वरूपां शिवां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारानिधिम् मुक्ताहारलसत्कीटरुचिरां पूर्णेन्दुवक्त्रप्रभां सिञ्जन्नूपुरकिङ्किणीमणिधरां पद्मप्रभाभासुरां सर्वाभीष्टफलप्रदां गिरिसुतां वाणीरमासेवितां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधिम् श्रीविद्यां शिववामभागनिलयां ह्रीङ्कारमन्त्रोज्ज्वलां श्रीचङ्काङ्कितबिन्दुमध्यवसितं श्रीमत्सभानायिकां श्रीमत्षण्मुखविघ्नराजजननीं श्रीमज्जगन्मोहिनीं मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधाम् श्रीमत्सुन्दरनायिकां वयहरां ज्ञानप्रदां निर्मलां श्यामाभां कमलासनार्चितपदां नारायणस्यानुजां वीणावेणुमृदङ्गवाद्यरसिकां नानाविधां वम्बिकां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारानिधिम् नानायोगिमुनीन्द्रहेषु वसितिं नानार्थसिद्धिप्रदां नानापुष्पविराजिताङ्घ्रियुगलं नारायणेनार्चितां नादब्रह्ममयीं परात्परतरां नानार्थतत्त्वात्मिकां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधाम् उद्यतमानुसहस्रकोटिसदृशां केयूरहारोज्ज्वलां बिम्बोष्ठिस्मितदन्तपङ्क्तिरुचिरां पीताम्बरालङ्कृतां विष्णुब्रह्मसुरेन्द्रसेवितपदां तत्त्वस्वरूपां शिवां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारानिधिम् मुक्ताहारलसत्कीटरुचिरां पूर्णेन्दुवक्त्रप्रभां सिञ्जन्नूपुरकिङ्किणीमणिधरां पद्मप्रभाभासुरां सर्वाभीष्टफलप्रदां गिरिसुतां वाणीरमासेवितां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं
कारुण्यवारां निधिं श्रीविद्यां शिववामभागनिलयां ह्रीङ्कारमन्त्रोज्ज्वलां श्रीचङ्काङ्कितबिन्दुमध्यवसितं श्रीमत्सभानायिकां श्रीमत्षण्मुखविघ्नराजजननीं श्रीमज्जगन्मोहिनीं मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधाम् श्रीमत्सुन्दरनायिकां वयहरां ज्ञानप्रदां निर्मलां श्यामाभां कमलासनार्चितपदां नारायणस्यानुजां वीणावेणुमृदङ्गवाद्यरसिकां नानाविधां वम्बिकां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारानिधिम् नानायोगिमुनीन्द्रहेषु वसितिं नानार्थसिद्धिप्रदां नानापुष्पविराजिताङ्घ्रियुगलं नारायणेनार्चितां नादब्रह्ममयीं परात्परतरां नानार्थतत्त्वात्मिकां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधाम् उद्यतभानुसहस्रकोटिसदृशां केयूरहारोज्ज्वलां बिम्बोष्ठिस्मितदन्तपङ्क्तिरुचिरां पीताम्बरालङ्कृतां विष्णुब्रह्मसुरेन्द्रसेवितपदां तत्त्वस्वरूपां शिवां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारानिधिम् मुक्ताहारलसत्कीटरुचिरां पूर्णेन्दुवक्त्रप्रभां सिञ्जन्नूपुरकिङ्किणीमणिधरां पद्मप्रभाभासुरां सर्वाभीष्टफलप्रदां गिरिसुतां वाणीरमासेवितां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधिं श्रीविद्यां शिववामभागनिलयां ह्रीङ्कारमन्त्रोज्ज्वलां श्रीचङ्काङ्कितबिन्दुमध्यवसितं श्रीमत्सभानायिकां श्रीमत्षण्मुखविघ्नराजजननीं श्रीमज्जगन्मोहिनीं मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधाम् श्रीमत्सुन्दरनायिकां वयहरां ज्ञानप्रदां निर्मलां श्यामाभां कमलासनार्चितपदां नारायणस्यानुजां वीणावेणुमृदङ्गवाद्यरसिकां नानाविधां वम्बिकां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारानिधिम् नानायोगिमुनीन्द्रहेषु वसितिं नानार्थसिद्धिप्रदां नानापुष्पविराजिताङ्घ्रियुगलं नारायणेनार्चितां नादब्रह्ममयीं परात्परतरां नानार्थतत्त्वात्मिकां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधाम् उद्यतभानुसहस्रकोटिसदृशां केयूरहारोज्ज्वलां बिम्बोष्ठिस्मितदन्तपङ्क्तिरुचिरां पीताम्बरालङ्कृतां विष्णुब्रह्मसुरेन्द्रसेवितपदां तत्त्वस्वरूपां शिवां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारानिधिम् मुक्ताहारलसत्कीटरुचिरां पूर्णेन्दुवक्त्रप्रभां सिञ्जन्नूपुरकिङ्किणीमणिधरां पद्मप्रभाभासुरां सर्वाभीष्टफलप्रदां गिरिसुतां वाणीरमासेवितां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधिम् श्रीविद्यां शिववामभागनिलयां ह्रीङ्कारमन्त्रोज्ज्वलां श्रीचङ्काङ्कितबिन्दुमध्यवसितं श्रीमत्सभानायिकां श्रीमत्षण्मुखविघ्नराजजननीं श्रीमज्जगन्मोहिनीं मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधाम् श्रीमत्सुन्दरनायिकां वयहरां ज्ञानप्रदां निर्मलां श्यामाभां कमलासनार्चितपदां नारायणस्यानुजां वीणावेणुमृदङ्गवाद्यरसिकां नानाविधां वम्बिकां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं
कारुण्यवारानिधिम् नानायोगिमुनीन्द्रहेषु वसितिं नानार्थसिद्धिप्रदां नानापुष्पविराजिताङ्घ्रियुगलं नारायणेनार्चिताम् नादब्रह्ममयीं परात्परतरां नानार्थतत्त्वात्मिकां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधाम् इति श्रीमच्छङ्कराचार्यकृतं मीनाक्षी पञ्चरत्नं सम्पूर्णम्।